शंकरी भक्ति भवते देवी ओम कृष्णालिका वै स्वाहा ओम घोर रूपे महाकाली सर्वशत्रु वशंकरी भक्ति भवते देवी ओम कृष्णालिका वै स्वाहा। ओम घोर रूपे महारावे सर्वदा वै स्वाहा। এই ফুলগুলো সামনে ফেলিয়ে এত বেশি করে গঙ্গা জল আছে, দুধের প্যাকেট ছিল না, সেটা বেশি করে গঙ্গা জল দাও। ওম ঘোর রূপে মহারাবে সর্বশত্রু বশঙ্করী ভক্তে ভবতে দেবী ওম কৃষ্ণালিকা ওই স্বাহা। ওম ঘোর রূপে ওম কৃষ্ণালিকা ওই স্বাহা। ओम भुव स्वाहा ओम सत् स्वाहा ओम भुव सत् स्वाहा ओम काली देवी नमस्तुभ्यं। ओम आदित्यादि स्वाहा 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 ओम भुव स्वाहा ओम आदित्यादि नवग्रह संतुष्ट भव मंगलं कुरु जगत्से ग्रहे होमं साधोमं सफलं। এধারে তোর বাতাসে এধারে তোর হতে পারে না। আরে আপনি সরে আসেন, সরে আসেন, দিচ্ছি আমরা কোন জায়গাতে লাগে।